देव्युवाच देवदेव महादेव त्रिकालज्ञमहेश्वर करुणाकरदेवेश भक्तानुग्रहकारक अष्टोत्तरशतं लक्ष्म्याः श्रोतुमिच्छामि तत्त्वतः ईश्वर उवाच देवि महाभागे महाभाग्यप्रदायकं सर्वैश्वर्यकरं पुण्यं सर्वपापप्रणाशनं सर्वदारिद्र्यशमनं श्रवणाद्भुक्तिमुक्तिदं राजवश्यकरं दिव्यं गुह्यद्गुह्यतमं परं दुर्लभं सर्वदेवानां चतुष्टिकलास्पदं पद्मादीनां वरान्तानां निधीनां नित्यदायकं संसेव्या मणिमाध्यश्च सिद्धिदं किमत्र बहुनोक्तेन देवी प्रत्यक्षदायकं तव प्रीत्याद्य वक्ष्यामि समाहितमनाशृणु अस्य श्रीलक्ष्मश्चोत्तरशतनामस्तोत्र महामन्त्रस्य महालक्ष्मीः देवता ीजं भुवनेश्वरी शक्ति ही। श्री महालक्ष्मी प्रसाद सिद्ध्य जपे विनियो ध्यानम् वंदे पद्माकरम प्रसन्नवदनं सौभाग्यदां भाग्यदां हस्ताभ्याम् भयप्रदाम् मणिगनैर्न नानाविधेर्भूषितां भक्ताभिष्टफलप्रदाम् हरिहरब्रह्मधिबिसेवितां पाश्वेपंकजसं कपदमिनीधि भिरयुक्तां सदाशक्तिभिः सरसिजनयने सरोजहस्ते धवलतराम् सुगन्धमाल्यशोभे भगवती हरि वल्लभे मनोज्ञे त्रिभुवनभूतिकरी प्रसीद मह्यं प्रकृतिं विकृतिं विद्यां सर्वभूतहितप्रदां श्रद्धां विभूतिं सुरभिं नमामि परमात्मिकाम् वाचं पद्मालयां पद्मां शुचिं स्वाहं स्वदां सुधां धन्यां हिरन्मयीं लक्ष्मीं नित्यपुष्टां विभावरीं अदितिं च दितिं दीप्तां वसुधां वसुधारिणीं मामि कमलां कान्तां क्षमां क्षीं क्रोधसम्भवाम् अनुग्रहपदां बुद्धिमनकां हरिवल्लभां अशोकाममृतां दीप्तां लोकशोकविनाशिनीं नमामि धर्मनिलयां करुणां लोकमातरं पद्मप्रियां पद्महस्तां पद्माक्षीं पद्मा पद्मसुन्दरीं पद्मोद्भवां पद्मा पद्ममुखीं पद्मनाभप्रियां रमां पद्ममालाधरं देवीं पद्मिनीं पद्मगन्धिनीं पुण्यगन्धा न्धां सुप्रसन्नां प्रसादाभिमुखीं प्रभां नमामि चन्द्रवदनां चन्द्रां चन्द्रसहोदरीं चतुर्भुजां चन्द्ररूपामिन्दिरामिन्दुशीतलां आह्लादजननीं पुष्टिं शिवां शिवकरीं शतीं विमलां विश्वजननीं तुष्टिं दारिद्र्यनाशिनीं प्रीतिपुष्करिणीं शान्तां शुक्लमाल्याम्बरां श्रियम् भास्करीं बिल्वनिलयां वरारोहं यशस्विनीं वसुन्धरामुदाराङ्गं हरिणीं हेममालिनीं धनधान्यकरीं सिद्धिं स्त्रैण सौम्यां शुभप्रदां नृपमेश्व गतानन्दां वरलक्ष्मीं वसुप्रदां शुभां हिरण्यप्राकारां समुद्रतनयां जयं नमामि मङ्गलां देवीं विष्णुवक्षस्थलस्थितां विष्णुपत्नीं प्रसन्नाक्ष ीं नारायणसमाश्रितां दारिद्र्यध्वंसिनीं देवीं सर्वोपद्रववारिणीं नवदुर्गां महाकालीं ब्रह्मविष्णुशिवात्मिकां त्रिकालज्ञानसम्पन्नां नमामि भुवनेश्वरीं लक्ष्मीं क्षीरसमुद्रराजतनयां श्रीरङ्गधामेश्वरीं दासीभूतसमस्तदेववनितां लोकैकदीपाङ्कुरां श्रीमन्मन्दकटाक्षलब्धविभवा ब्रह्मेन्द्र गङ्गाधरां त्वान्त्रैलोक्यकुटुम्बिनीं नरसिजां वन्दे मुकुन्दप्रियां मातर्नमामि कमले कमलायताक्षी श्रीविष्णुहृत्कमलवासिनी विश्वमातः क्षीरोदजे कमलकोमलगर्भगौरी लक्ष्मीप्रसीद सततं नमतां शरण्ये त्रिकालं यो जपे षण्मासं विजितेन्द्रियः दारिद्र्यध्वंसनं कृत्वा सर्वमाप्नोत्ययत्नतः देवी नाम सहस्रेषु पुण्यमश्चोत्तरं शतं येन श्रियमवाप्नोति कोटिजन्म धीमान भृगुवारे शतं धीमान् पटेद्वत्सरमात्रकम् अष्टैश्वर्यमवाप्नोति कुबेरा इव भूतले दारिद्र्यमोचनं नाम स्तोत्रमम् शतं येन श्रिय यम माप्नोति कोटि जन्म दरिद्रतह भुक्त्वा दूविपुलान भोगा नस्यास्य प्रातः काले पठे नित्यं सर्व दुःखोपशान्तये पటం स्तुचिन्तये देवीं सर्वाभरणभूषिताम्